अथ श्री पितृस्तोत्रम् रुचिरुवाच। नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतां देवैरपि हि तर्प्यन्ते ये श्राद्धेषु स्वधोत्तरैः। नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः। नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकलैः रूपहारैरनुत्तमैः। नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्ऋद्धिमात्यन्तिकीं परां। नमस्येऽहं पितॄन् मर्त्ये रर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्टं लोकपुष्टिप्रदायिनः। नमस्येऽहं पितॄन् विप्रे रर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः। नमस्येऽहं पितॄन्येवै तर्प्यन्तेरण्यवासिभिः वन्यैः श्राद्धैर्यताहारैस्तपोनिर्धूतकल्मषैः। नमस्येऽहं पितॄन् विप्रेर्नैष्ठिकैर्धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः। नमस्येऽहं पितॄन् छाध्ये राजान्यस्तर्पयन्ति यान् कव्यैरशेषैर्विधिवलो कद्वयफलप्रदान्। नमस्येऽहं पितॄन् वैश्ये रर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः। नमस्येऽहं पितॄन् छाध्ये शूद्रैरपि च भक्तितः सन्तर्प्यते जगत्कृत्स्नं नाम्नाख्यातः सुकालिनः। नमस्येऽहं पितॄन् छाध्ये पाताले ये महासुरैः सन्तर्प्यन्ते सुधाहारास्त्यक्तदम्भमदः सदा। नमस्येऽहं पितॄन् छाध्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवनागैः कामानभीप्सुभिः। नमस्येऽहं पितृच्छाध्ये सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्र भोगसम्पत्समन्वितैः। पितॄन्नमस्ये निवसन्ति साक्षाद्दि देवलोकेऽथ महीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतिच्छन्तु मयोपनीतम्। पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून्। पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ प्रदानशक्तः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु। तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरत्नानि महागृहाणि। सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो येर्गन्धादिना पुष्टिमितो व्रजन्तु। येषां हुतेऽग्नौ हविषा च त्रिप्रिये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्रयान्तो। काव्यान्यशेषाणि च यान्यभीष्टान् यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प
गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतोर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीलीप्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोर्स्रन्ति कव्यानि शुभाहृतानि तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्ष्यासि भूतान्यसुरास्तथोग्रा तिर्नाशनन्तो त्वशिवं प्रजानाम् आद्यः सुराणाममरेश पूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निष्वात्ता वर्हिसदम् आज्यपाः सोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निष्वात्ताः पितृगणाः प्राचीं रक्षन्तु मे दिशां तथा बर्हिषदः पान्तु याम्यां मे पितरः सदा प्रतीचीमाज्यपास्तद्वदुदीचीमपि सोमपाः रक्ष्यो भूतपिशाचेभ्यस्तथैवासुरदोषतः सर्वतः पितरो रक्ष्यां कुर्वन्तु मम नित्यशः विश्वो विश्वगुराराध्यो धर्मो धन्यः शुभाननः भूतिदो भूतिकृदभूतिः पितॄणां ये गणा नव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्धः षडिमे ते गणः स्मृताः वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्तैते च गणाः स्मृताः महान् महात्मा महितो महिमावान् महाबलः गणः पञ्च तथैवेते पितॄणां पापनाशनाः सुखदो धनदश्चान्यो धर्मदोऽन्यश्च भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् 31 पितृगणा येर्व्याप्तमखिलं जगत् त एवात्र पितृगणास्तुष्यन्तु च मादाहितात् नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतं देवैरपि हि तर्प्यन्ते ये श्राद्धेषु स्वधोत्तरैः नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकलैः रूपहारैरनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्ऋद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्यैरर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्टं लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रैरर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्येवै तर्प्यन्तेरण्यवासिभिः वन्यैः श्राद्धैर्यताहारैस्तपोनिर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकैर्धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् छाद्यै राजान्यस्तर्पयन्ति यान्
कव्येरशेषैर्विधिवलो कद्वय फलप्रदान् नमस्येऽहं पितॄन् वैश्ये रर्च्यं ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितॄन् छाद्ये शूद्रैरपि च भक्तितः संतर्प्यते जगत्कृत्स्नं नाम्नाख्यातः सुकालिनः नमस्येऽहं पितॄन् छाद्ये पाताले ये महासुरेः संतर्प्यन्ते सुधाहारास्त्यक्तदम्भमदेः सदा नमस्येऽहं पितॄन् छाद्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवनागैः कामानभीप्सुभिः नमस्येऽहं पितृच्छाद्ये सर्पैः संतर्पितान् सदा तत्रैव विधिमन्मन्त्र भोगसम्पत्समन्वितैः पितॄन्नमस्ये निवसन्ति साक्षाद्ये देवलोकेऽथ महीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतिच्छन्तु मयोपनीतम् पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ प्रदानशक्तः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरत्नानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो येर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च त्रिप्रिये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्रयान्तो काव्यान्यशेषाणि च यान्यभीष्टान् यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतोर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीलीप्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोर्स्रन्ति कव्यानि शुभाहृतानि तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्ष्यासि भूतान्यसुरास्तथोग्रा तिर्नाशनन्तो त्वशिवं प्रजानाम् आद्यः सुराणां मम रेषपूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निष्वात्ता वर्हिषद आज्यपाः सोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निष्वात्ताः पितृगणाः प्राचीं रक्षन्तु मे दिशां तथा बर्हिषदः पान्तु याम्यां मे पितरः सदा प्रतीचीमाज्यपास्तद्वदुदीचीमपि सोमपाः रक्ष्यो भूतपिशाचेभ्यस्तथैवासुरदोषतः सर्वतः पितरो रक्ष्यां
कुर्वन्तु मम नित्यशः विश्वो विश्वगुराराध्यो धर्मो धन्यः शुभाननः भूतिदो भूतिकृदभूतिः पितॄणां ये गणा नव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्धः षडिमे ते गणः स्मृताः वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्त ते च गणाः स्मृताः महान् महात्मा महितो महिमावान् महाबलः गणः पञ्च तथैवेते पितॄणां पापनाशनाः सुखदो धनदश्चान्यो धर्मदोऽन्यश्च भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् 31 पितृगणा येर्व्याप्तमखिलं जगत् त एवात्र पितृगणास्तुष्यन्तु च मादाहितात् नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतम् देवैरपि हि तर्प्यन्ते ये श्राद्धेषु स्वधोत्तरैः नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकलैः रूपहारैरनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्ऋद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्ये रर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्टं लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रे रर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्येवै तर्प्यन्तेरण्यवासिभिः वन्यैः श्राद्धैर्यताहारैस्तपो निर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकैर्धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् छाद्ये राजान्यस्तर्पयन्ति यान् कव्यैरशेषैर्विधिवलो कद्वयफलप्रदान् नमस्येऽहं पितॄन् वैश्ये रर्च्यन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितॄन् छाद्ये शूद्रैरपि च भक्तितः सन्तर्प्यते जगत्कृत्स्नं नाम्नाख्यातः सुकालिनः नमस्येऽहं पितॄन् छाद्ये पाताले ये महासुरैः सन्तर्प्यन्ते सुधाहारास्त्यक्तदम्भमदः सदा नमस्येऽहं पितॄन् छाद्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवनागैः कामानभीप्सुभिः नमस्येऽहं पितृच्छाद्ये सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्र भोगसम्पत्समन्वितैः पितॄन्नमस्ये निवसन्ति साक्षाद्दि देवलोकेऽथ महीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतिच्छन्तु मयोपनीतम् पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ प्रदानशक्तः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान्
सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरत्नानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो येर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च त्रिप्रिये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरेरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्र यान्तो काव्यान्यशेषाणि च यान्यभीष्टान् यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतोर्चां मासान्तपूज्या भुवि एष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीलीप्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोर्स्रन्ति कव्यानि शुभाहृतानि तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्ष्यासि भूतान्यसुरास्तथोग्रा तिर्नाशनन्तो त्वशिवं प्रजानाम् आद्यः सुराणां मम रेषपूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निष्वात्ता वर्हिसदम् आज्यपाः सोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निष्वात्ताः पितृगणाः प्राचीं रक्षन्तु मे दिशां तथा बर्हिषदः पान्तु याम्यां मे पितरः सदा प्रतीचीमाज्यपास्तद्वदुदीचीमपि सोमपाः रक्ष्यो भूतपिशाचेभ्यस्तथैवासुरदोषतः सर्वतः पितरो रक्ष्यां कुर्वन्तु मम नित्यशः विश्वो विश्वगुराराध्यो धर्मो धन्यः शुभाननः भूतिदो भूतिकृदभूतिः पितॄणां ये गणा नव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्धः षडिमे ते गणः स्मृताः वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्त ते च गणाः स्मृताः महान् महात्मा महितो महिमावान् महाबलः गणः पञ्च तथैवेते पितॄणां पापनाशनाः सुखदो धनदश्चान्यो धर्मदोन्यश्च भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् 31 पितृगणा येर्व्याप्तमखिलं जगत् त एवात्र पितृगणास्तुष्यन्तु च मादाहितात् नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतं देवैरपि हि तर्प्यन्ते ये श्राद्धेषु स्वधोत्तरैः नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकलैः रूपहारैरनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्
रिद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन्मर्त्ये रर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्टं लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रे रर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्येव तर्प्यन्तेरण्यवासिभिः वन्यैः श्राद्धैर्यताहारैस्तपो निर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रेर्नैष्ठिकैर्धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्येऽहं पितॄंश्चाध्ये राजान्यस्तर्पयन्ति यान् कव्यैरशेषैर्विधिवलो कद्वयफलप्रदान् नमस्येऽहं पितॄन् वैश्ये रर्च्यन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितॄंश्चाध्ये शूद्रैरपि च भक्तितः संतर्प्यते जगत्कृत्स्नं नाम्नाख्यातः सुकालिनः नमस्येऽहं पितॄंश्चाध्ये पाताले ये महासुरैः संतर्प्यन्ते सुधाहारास्त्यक्तदम्भमदः सदा नमस्येऽहं पितॄंश्चाध्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवनागैः कामानभीप्सुभिः नमस्येऽहं पितॄंश्चाध्ये सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्र भोगसम्पत्समन्वितैः पितॄन्नमस्ये निवसन्ति साक्षाद्दि देवलोकेऽथ महीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतिच्छन्तु मयोपनीतम् पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ प्रदानशक्तः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरत्नानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो येर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च त्रिप्रिये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्रयान्तो काव्यान्यशेषाणि च यान्यभीष्टान् यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतोर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीलीप्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोर्स्रन्ति कव्यानि शुभाहृतानि
तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्ष्यासि भूतान्यसुरास्तथोग्रा तिर्नाशनन्तो त्वशिवं प्रजानाम् आद्यः सुराणां मम रेषपूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निष्वात्ता वर्हिसदम् आज्यपाः सोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निष्वात्ताः पितृगणाः प्राचीं रक्षन्तु मे दिशम् तथा बर्हिषदः पान्तु याम्यां मे पितरः सदा प्रतीचीमाज्यपास्तद्वदुदीचीमपि सोमपाः रक्ष्यो भूतपिशाचेभ्यस्तथैवासुरदोषतः सर्वतः पितरो रक्ष्यां कुर्वन्तु मम नित्यशः विश्वो विश्वगुराराध्यो धर्मो धन्यः शुभाननः भूतिदो भूतिकृदभूतिः पितॄणां ये गणा नव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्धः षडिमे ते गणः स्मृताः वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्तैते च गणाः स्मृताः महान् महात्मा महितो महिमावान् महाबलः गणः पञ्च तथैवेते पितॄणां पापनाशनाः सुखदो धनदश्चान्यो धर्मदोऽन्यश्च भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् 31 पितृगणा येर्व्याप्तमखिलं जगत् त एवात्र पितृगणास्तुष्यन्तु च मादाहितात् नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतम् देवैरपि हि तर्प्यन्ते ये श्राद्धेषु स्वधोत्तरैः नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकलैः रूपहारैरनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्ऋद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्यैरर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्टं लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रैरर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्येवै तर्प्यन्तेरण्यवासिभिः वन्यैः श्राद्धैर्यताहारैस्तपो निर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकैर्धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् छाध्ये राजान्यस्तर्पयन्ति यान् कव्यैरशेषैर्विधिवलो कद्वयफलप्रदान् नमस्येऽहं पितॄन् वैश्यैरर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितॄन् छाध्ये शूद्रैरपि च भक्तितः सन्तर्प्यते जगत्कृत्स्नं नाम्नाख्यातः सुकालिनः नमस्येऽहं पितॄन् छाध्ये पाताले ये महासुरैः सन्तर्प्यन्ते सुधाहारास्त्यक्तदम्भमदः सदा नमस्येऽहं पितॄन् छाध्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवनागैः
कामानभीप्सुभिः नमस्येऽहं पितृच्छाद्यैः सर्पैः सन्तर्पितान् सदा तत्रैव विधिमन्मन्त्र भोगसम्पत्समन्वितैः पितॄन्नमस्ये निवसन्ति साक्षाद्दि देवलोकेऽथ महीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतिच्छन्तु मयोपनीतम् पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ प्रदानशक्तः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरत्नानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो येर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च त्रिप्रिये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णे स्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्रयान्तो काव्यान्यशेषाणि च यान्यभीष्टान् यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतोर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीलीप्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोर्स्रन्ति कव्यानि शुभाहृतानि तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्ष्यासि भूतान्यसुरास्तथोग्रा तिर्नाशनन्तो त्वशिवं प्रजानाम् आद्यः सुराणां मम रेषपूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निष्वात्ता वर्हिसद आज्यपाः सोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निष्वात्ताः पितृगणाः प्राचीं रक्षन्तु मे दिशां तथा बर्हिषदः पान्तु याम्यां मे पितरः सदा प्रतीचीमाज्यपास्तद्वदुदीचीमपि सोमपाः रक्ष्यो भूतपिशाचेभ्यस्तथैवासुरदोषतः सर्वतः पितरो रक्ष्यां कुर्वन्तु मम नित्यशः विश्वो विश्वगुराराध्यो धर्मो धन्यः शुभाननः भूतिदो भूतिकृदभूतिः पितॄणां ये गणा नव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्धः षडिमे ते गणः स्मृताः वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्तैते च गणाः स्मृताः महान् महात्मा महितो महिमावान् महाबलः गणः पञ्च तथैवेते पितॄणां पापनाशनाः सुखदो धनदश्चान्यो धर्मदोऽन्यश्च भूतिदः पितॄणां कथ्यते चैव
तथा गणचतुष्टयम् 31 पितृगणा येर्व्याप्तमखिलं जगत् त एवात्र पितृगणास्तुष्यन्तु च मदाहितात् नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतम् देवैरपि हि तर्प्यन्ते ये श्राद्धेषु स्वधोत्तरैः नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकले रूपहारैरनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्ऋद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्ये रर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्टं लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रे रर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्येव तर्प्यन्तेरण्यवासिभिः वन्यैः श्राद्धैर्यताहारैस्तपोनिर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रेर्नैष्ठिकैर्धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् छाध्ये राजान्यस्तर्पयन्ति यान् कव्यैरशेषैर्विधिवलो कद्वयफलप्रदान् नमस्येऽहं पितॄन् वैश्ये रर्च्यन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितॄन् छाध्ये शूद्रैरपि च भक्तितः सन्तर्प्यते जगत्कृत्स्नं नाम्नाख्यातः सुकालिनः नमस्येऽहं पितॄन् छाध्ये पाताले ये महासुरैः सन्तर्प्यन्ते सुधाहारास्त्यक्तदम्भमदः सदा नमस्येऽहं पितॄन् छाध्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवनागैः कामानभीप्सुभिः नमस्येऽहं पितृच्छाध्ये सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्र भोगसम्पत्समन्वितैः पितॄन्नमस्ये निवसन्ति साक्षाद्दि देवलोकेऽथ महीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतिच्छन्तु मयोपनीतम् पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ प्रदानशक्तः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरत्नानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो येर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च त्रिप्रिये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्र यान्तु काव्यान्यशेषाणि च यान्यभीष्टान्
यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतोर्चां मासान्तपूज्या भुवि एष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीलीप्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोर्स्रन्ति कव्यानि शुभाहृतानि तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्ष्यासि भूतान्यसुरास्तथोग्रा तिर्नाशनन्तो त्वशिवं प्रजानाम् आद्यः सुराणाम् ममरेशपूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निष्वात्ता वर्हिसदम् आज्यपाः सोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निष्वात्ताः पितृगणाः प्राचीं रक्षन्तु मे दिशां तथा बर्हिषदः पान्तु याम्यां मे पितरः सदा प्रतीचीमाज्यपास्तद्वदुदीचीमपि सोमपाः रक्ष्यो भूतपिशाचेभ्यस्तथैवासुरदोषतः सर्वतः पितरो रक्ष्यां कुर्वन्तु मम नित्यशः विश्वो विश्वगुराराध्यो धर्मो धन्यः शुभाननः भूतिदो भूतिकृदभूतिः पितॄणां ये गणा नव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्धः षडिमे ते गणः स्मृताः वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्त ते च गणाः स्मृताः महान् महात्मा महितो महिमावान् महाबलः गणः पञ्च तथैवेते पितॄणां पापनाशनाः सुखदो धनदश्चान्यो धर्मदोन्यश्च भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् 31 पितृगणा येर्व्याप्तमखिलं जगत् त एवात्र पितृगणास्तुष्यन्तु च मादाहितात् नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतं देवैरपि हि तर्प्यन्ते ये श्राद्धेषु स्वधोत्तरैः नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकलैः रूपहारैरनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्ऋद्धिमात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्यैरर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्टं लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रैरर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्येऽहं पितॄन्येवै तर्प्यन्तेरण्यवासिभिः वन्यैः श्राद्धैर्यताहारैस्तपो निर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकैर्धर्मचारिभिः ये संयतात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः
नमस्येऽहं पितॄंश्चाध्ये राजान्यस्तर्पयन्ति यान् कव्यैरशेषैर्विधिवलो कद्वय फलप्रदान् नमस्येऽहं पितॄन् वैश्ये रर्च्यन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितॄंश्चाध्ये शूद्रैरपि च भक्तितः संतर्प्यते जगत्कृत्स्नं नाम्नाख्यातः सुकालिनः नमस्येऽहं पितॄंश्चाध्ये पाताले ये महासुरैः संतर्प्यन्ते सुधाहारास्त्यक्तदम्भमदः सदा नमस्येऽहं पितॄंश्चाध्ये रर्चन्ते ये रसातले भोगैरशेषैर्विधिवनागैः कामानभीप्सुभिः नमस्येऽहं पितॄंश्चाध्ये सर्पैः संतर्पितान् सदा तत्रैव विधिमन्मन्त्र भोगसम्पत्समन्वितैः पितॄन्नमस्ये निवसन्ति साक्षाद्दि देवलोकेऽथ महीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतिच्छन्तु मयोपनीतम् पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरः क्लेशविमुक्तिहेतून् पितॄन्नमस्ये दिवि ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ प्रदानशक्तः सकलेप्सितानां विमुक्तिदायेनाभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरत्नानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो येर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च त्रिप्रिये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्रयान्तो काव्यान्यशेषाणि च यान्यभीष्टान् यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतोर्चां मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीलीप्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोर्स्रन्ति कव्यानि शुभाहृतानि तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्ष्यासि भूतान्यसुरास्तथोग्रा तिर्नाशनन्तो त्वशिवं प्रजानाम् आद्यः सुराणां मम रेषपूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निष्वात्ता वर्हिषद आज्यपाः सोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निष्वात्ताः पितृगणाः प्राचीं रक्षन्तु मे दिशां तथा बर्हिषदः पान्तु याम्यां मे पितरः सदा प्रतीचीमाज्यपास्तद्वदुदीचीमपि सोमपाः रक्ष्यो भूतपिशाचेभ्यः
तथैवासुरदोषतः सर्वतः पितरो रक्ष्यां कुर्वन्तु मम नित्यशः। विश्वो विश्वगुराराध्यो धर्मो धन्यः शुभाननः। भूतिदो भूतिकृदभूतिः पितॄणां ये गणा नव। कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः। कल्यता हेतुरन्धः षडिमे ते गणः स्मृताः। वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा। विश्वपाता तथा धाता सप्तैते च गणः स्मृताः। महान् महात्मा महितो महिमावान् महाबलः गणः पञ्च तथैवेते पितॄणां पापनाशनाः। सुखदो धनदश्चान्यो धर्मदोऽन्यश्च भूतिदः। पितॄणां कथ्यते चैव तथा गणचतुष्टयम्। 31 पितृगणा येर्व्याप्तमखिलं जगत् त एवात्र पितृगणास्तुष्यन्तु च मदाहितात्।